सब दिनपानी पाठ्यंते उपशास्त्री द्वितीय वर्षम अनुवाद प्रथम पत्रम सामान्य संस्कृतम पठत पठत इति सत्री प्रत्ययो वर्तते यम अर्थोऽस्ति वह पढ़ते हुए आता है, ये दोनों पढ़ते ही आते हैं, ये लोग पढ़ते आते हैं। सह पठन आगच्छति तव पठन्तौ आगच्छन्तः ते पठन्तः आगच्छन्ति पठन पठन्तौ पठन्तः पठन्तं पठन्तौ पठतः पठतः पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतु पठतां पठति पठतु पठत्सु हे पठन् हे पठन्तौ हे पठन्तौ संस्कृत व्याकरण वा हिंदी व्याकरण है संज्ञानुसारम अर्थात कर्तानुसारम अर्थात विशेष्यानुसारम विशेष्यम अनुगमति सर्वनाम अनुगमति यथा रामः पठन आगच्छति राम पढ़ते हुए आता है राम पढ़ते हुए आता है अत्र सप्री इति प्रत्यय सातत्य बोधकस्य नाम भवति निरन्तरं दिशि मध्य विराम काल दृश्य पठन पठन तो पठन स्त्रीलिंग से पठत
तस्य रूपं ई प्रत्ययोजयित्वा नदीवत् रूपाणि भवन्ति पठन्ति नदी नद्यो नद्यः पठन्ति पठन्त्यो पठन्त्यः इत्यर्थं पठत् हलन् पुलिङ्ग शब्दः अस्ति विशेष्य परिवर्तने कृते सति रूपे परिवर्तनं भवति सा पठन्ति आगच्छन्ति बालिके पठन्तः आगच्छन्तः बालिका बालिका पठन्ति आगच्छन्ति बालिके पठन्त्य आगच्छतः बालिका पठन्त्य आगच्छन्ति पठत् इत्यस्य प्रयोगः अत्र विशेषणवत् पठन् पठन्तौ पठन्तः पठन्तं पठन्तौ पठतः पठता पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतो पठतां पठति पठतो पठतु हे पठन् हे पठन्तौ हे पठन्तः पठत् पुलिङ्गरूपे उपयुजितः हलन्त् पुलिङ्गा नकारात् पुलिङ्गः आत्मन् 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 हलन् पुलिङ्गः अन्त्येन यदर्थं नकारान् पुलिङ्गो वर्तते आत्मन् आत्मा आत्मानो आत्मानः आत्मानम् आत्मानो आत्मनः आत्मना आत्मभ्याम् आत्मभि आत्मने आत्मभ्याम् आत्मभ्यः आत्मनः आत्मभ्याम् आत्मभ्यः आत्मनः आत्मनो आत्मना आत्मनि आत्मनो आत्मसु हे आत्मन् हे आत्मानो हे आत्मनः इतः इतः आत्मभ्याम् इतः आत्मभ्याम् इति पर्यन्तं साम्यं दृश्यते आत्मनो आत्मनो तत्र स्थाने अपि साम्यं दृश्यते आत्मा अस्ति अयम् आत्मा अस्ति आत्मा है आत्मा आत्मानो आत्मानः आत्मानम् आत्मानो आत्मनः राजन् राजन् हलन्त् पुलिङ्गः नकरात् पुलिङ्गः राजा राजानो राजानः राजानं राजानो राज्ञः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञो राज्ञां राज्ञी राजनी राज्ञो राजसु हि राजन् हि राजानो राजानः राजा अस्ति राजानो अस्तः राजानः सन्ति सः राजानं पश्यति सा राजानं पश्यति
रागी गुना भवन्ति राज्ञः दशरथस्य चत्वारः पुत्राः सन् स्वन् कुत्ता हलन् पुलिङ्गः नगरान् पुलिङ्गः स्वान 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 स्वान